तक्ष ध्वज प्रणाम 1 2 3 प्रार्थना नमस्ते सदा वत्सले मातृभूमे नमस्ते सदा वत्सले मातृभूमे त्वया हिन्दुभूमे सुखं वर्धितोऽहम् त्वया हिन्दुभूमे सुखं वर्धितोऽहम् महामङ्गले पुण्यभूमे त्वदर्थे महामङ्गले पुण्यभूमे त्वदर्थे पतत्वेशकायो नमस्ते नमस्ते पतत्वेशकायो नमस्ते नमस्ते प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता इमे सादरं त्वां नमामो वयम् इमे सादरं त्वां नमामो वयम् त्वदीयाय कार्याय बद्धा कटीयम् त्वदीयाय कार्याय बद्धा कटीयम् शुभामाशिषं देहि तत्पूर्तये शुभामाशिषं देहि तत्पूर्तये अजय्याञ्च विश्वस्य देहि शक्तिम् अजय्यां च विश्वस्य देहि शक्तिम् सुशीलं जगत्येननं ब्रह्म भवेत् सुशीलं जगद्येन नम्रं भवेत् श्रुतं चैव यत्कण्टकाकीर्णमार्गम् श्रुतं चैव यत्कण्टकाकीर्णमार्गम् स्वयं स्वीकृतन्न सुघङ्कारे स्वयं स्वीकृतं न सुगं कार्ये समुत्कर्षनिःश्रेयसस्यैक्यमुग्रम् समुत्कर्षश्रेयसस्यैकमुग्रम् परं सादरं नाम वीरव्रतम् परं साधनं नाम वीरव्रतम् तदन्ता सफुर्त्वक्षया देयनिष्ठा तदन्तः सवृत्वक्षया ध्येयनिष्ठा दन्तप्रजागर्तु तीव्रानिशम् कृतन्तः प्रजागर्तु तीव्रानिशम् विजेत्री च न संहताकारशक्तिर् विजेत्री च न संहताकारशक्तिर् विधाय स धर्मस्य संरक्षणम् विधायास्य धर्मस्य संरक्षणम् परं वै भवनेतु मे तत्सुराष्ट्रम् परं वै भवन्नेतु मे तत्स्वराष्ट्रम् समर्था भवत्वा शिशार्धेवशम् समर्था भवत्वा शिशा ते वृषम् भारत माता की जय। भारत माता की जय। ध्वज प्रणाम 1 2 3 संघ वीर